आवृत्याकाशमार्गेण जवेन स्म गतौ भृशं मध्यं प्राप्ते च सूर्ये तु जटायुरवसीदति। पदच्छेदः आवृत्याकाशमार्गेण आवृत्या अधिकम् आकाशमार्गेण जटायुरवसीदति जटायुः अधिकम् अवसीदति। अन्वयः अर्थः आकाशमार्गेण गगनमार्गेण आवृत्य आवर्तनं कृत्वा भृशम् अत्यन्तं जवेन वेगेन गतौ गतवन्तौ सूर्ये आदित्ये मध्यं प्राप्ते मध्यमागते तु जटायुः मम कनिष्ठः अवसीदति स्म विषीदति स्म। सारांशः आकाशमार्गेण आवर्तनपूर्वकम् आवाम् अत्यन्तं वेगेन गतवन्तौ। यदा सूर्यः मध्यं प्राप्तः मध्याह्नो जातः तदा जटायुः श्रान्तः भवति स्म। सविशेषप्रयोगः स्म इति अव्ययस्य योगे लट्लकारस्य भूतकालार्थः